हरिः ॐ मा गणानां त्वा गणपतिगं हवामहे प्रियाणां त्वा प्रियपतिगं हवामहे निधीनां त्वा निधिपतिगं हवामहे वसो मम आहमजानि गर्वधमात्वमजासि गर्वधम्मा। ॐ नमो भगवते गजाननाय। मन्त्रगर्भ श्रीगणपतिस्तोत्रम्। नमो गणपते तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणादस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। सत्त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजितः। चरणस्मरणात्तेऽपि सुरब्रह्माद्यायशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरूयतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्म समीरिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमागुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न परिस्पर्शयतो मतिः। त्वां न हेरम्बकुत्रापि परतन्त्र त्वमीशते। सत्त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृण्वर्वकोक्तिवान्। सत्कवीनां मध्य एव नैकान् वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्याविधिं जाने त्वं प्रसीदाद्य केवलम्। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञात्वा वदान्यस्तेऽस्मीति बुभ्रे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धर। प्रणामं कुर्वतोऽनेन सदानन्दप्रसीद मे।